शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नो मन्दः प्रचोदयात्। शनैश्चराष्टोत्तरशतनामावलिः ॐ शनैश्चराय नमः, ॐ शान्ताय नमः, ॐ सर्वाभीष्टप्रदायिने नमः, ॐ शरण्याय नमः, ॐ वरेण्याय नमः, ॐ सर्वेशाय नमः, ॐ सौम्याय नमः, ॐ सुरमन्द्याय नमः, ॐ सुरलोकविहारिणे नमः, ॐ सुखासनोपविष्टाय नमः, ॐ सुन्दराय नमः, ॐ घणाय नमः, ॐ घणरूपाय नमः, ॐ घणाभरणधारिणे नमः, ॐ घणसारविलेपाय नमः, ॐ खद्योताय नमः, ॐ मन्दाय नमः, ॐ मन्दज्येष्ठाय नमः, ॐ महनीयगुणात्मने नमः, ॐ मध्यपावनपादाय नमः, ॐ महेशाय नमः, ॐ छायापुत्राय नमः, ॐ शर्वाय नमः, ॐ शतधूलीरधारिणे नमः, ॐ चरस्थिरस्वभावाय नमः, ॐ चञ्चलाय नमः, ॐ नीलवर्णाय नमः, ॐ नित्याय नमः, ॐ नीलाञ्जननिभाय नमः, ॐ नीलाम्बरविभूषाय नमः, ॐ निश्चलाय नमः, ॐ वेद्याय नमः, ॐ विधिरूपाय नमः, ॐ विरोधाधारभूमये नमः, ॐ वेदास्पदस्वभावाय नमः, ॐ वज्रदेहाय नमः, ॐ वैराग्यदाय नमः, ॐ वीराय नमः, ॐ वीतरोगभयाय नमः, ॐ विवत्परम्परेशाय नमः, ॐ विश्ववन्द्याय नमः, ॐ गृध्रवाहाय नमः, ॐ गूढाय नमः, ॐ कूर्माङ्गाय नमः, ॐ गुरूपिणे नमः, ॐ कुत्सिताय नमः, ॐ गुणाढ्याय नमः, ॐ गोचराय नमः, ॐ अविद्यामूलनाशाय नमः, ॐ विद्याविद्यास्वरूपिणे नमः, ॐ आयुष्यकारणाय नमः, ॐ आपदुद्धर्त्र्यै नमः, ॐ विष्णुभक्ताय नमः, ॐ वशिने नमः, ॐ विविधागमवेदिने नमः, ॐ विधिस्तुत्याय नमः, ॐ वन्द्याय नमः, ॐ विरूपाक्षाय नमः, ॐ वरिष्ठाय नमः, ॐ गरिष्ठाय नमः, ॐ वज्राङ्कुशधराय नमः, ॐ वरदाय नमः, ॐ वरहस्ताय नमः, ॐ आम्नाय नमः, ॐ ज्येष्ठावत्नीसमेधाय नमः, ॐ श्रेष्ठाय नमः, ॐ मितभाजिने नमः, ॐ अष्टौघनाशाय नमः, ॐ आर्यपुष्टिदाय नमः, ॐ स्तुत्याय नमः, ॐ स्तोत्रगम्याय नमः, ॐ भक्तिवश्याय नमः, ॐ भाणवे नमः, ॐ भानुपुत्राय नमः, ॐ भव्याय नमः, ॐ भावनाय नमः, ॐ धनुर्मण्डलसंस्थाय नमः, ॐ धनधाय नमः, ॐ धनुष्मते नमः, ॐ धनुप्रकाशदेहाय नमः, ॐ तामसाय नमः, ॐ अशेषजनवन्द्याय नमः, ॐ विशेषफलदायिने नमः,
ॐ वशीकृतजनेशाय नमः ॐ पशूनां पतये नमः ॐ केचराय नमः ॐ खगेशाय नमः ॐ गणनीलाम्बराय नमः ॐ कारुण्यमानसाय नमः ॐ आर्यगणस्तुत्याय नमः ॐ नीलक्षत्राय नमः ॐ नित्याय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ निरामयाय नमः ॐ निन्द्याय नमः ॐ वन्दनीयाय नमः ॐ धीराय नमः ॐ दिव्यदेहाय नमः ॐ दीनार्तिहरणाय नमः ॐ दैन्यनाशकराय नमः ॐ आर्यजनकन्याय नमः ॐ क्रूराय नमः ॐ क्रूरचेष्टाय नमः ॐ कामक्रोधकराय नमः ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः ॐ परिभोषितभक्ताय नमः ॐ परभीतिहराय नमः ॐ भक्तसङ्घमनोभीष्टबलदाय नमः शनैश्चराष्टकम् कोणान्तको रौद्रयमोऽथ बभ्रुः कृष्णशनिः पिङ्गल एव मन्दः नित्यम् स्मृतो यो हरते च पीडाम् तस्मै नमः श्रीरविनन्दनाय सुरासुराः किम् पुरुषा गणेन्द्राः गन्धर्वविद्याधर किन्नराश्च भजन्ति पीडाम् विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय तैलाय शैर्माषगुणप्रदानैः स्नानैर्फलालोत्रफलैर्यवाद्यैः प्रीणाति सर्वान्निजवासरेयः तस्मै नमः श्रीरविनन्दनाय स्रष्टा स्वयम्भूर्भुवनत्रयस्य त्राता हरिः संहरणः पिनाकी एकस्त्रिता ऋग्यजुस्साममूर्तिः तस्मै नमः श्रीरविनन्दनाय नरा नरेन्द्राः पशवो मृगेन्द्राः त्वन्ये जये कीटपतङ्गभृङ्गाः पीड्यन्ति वेदाष्टमृगस्थितेन तस्मै नमः श्रीरविनन्दनाय देशाश्च दुर्गाणि वनानि यत्र ग्रामाणि वेशाः पुरपट्टणानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायाम् यो योगिभिस्तेयतमोऽधिसूक्ष्मः तस्मै नमः श्रीरविनन्दनाय माषैः स्त्रिलैः कम्बलधेनुदानैः लोहेन नीलाम्बरदानगो वा न पीडयेत्यो निजवासरेण तस्मै नमः श्रीरविनन्दनाय अन्यप्रदेशात् स्वगृहम् प्रविष्टः त्वनीयवारेषु सुखी नरः स्यात् गृहाद्गतो यो नयतः प्रयाति तस्मै नमः श्रीरविनन्दनाय शन्यष्टकम् यः पठति प्रभाते नित्यम् स्वपुत्रैर्पशुबान्धवैश्च करोति राज्यम् भुविभोगसौख्यम् प्राप्नोति निर्वाणपदम् तदान्ते को नस्तपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिष्यदीश्चरो मन्दः पिप्पलातेन संस्तुतः एतानि शनि नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडाः न भवन्ति कदाचन शनैश्चरकवचम् ॐ अस्य श्रीशनैश्चरकवचमन्त्रस्य कश्यपर्णिः
अनुष्टुप्छन्दः रविपुत्रो मन्दगतिर्देवता शं बीजम् नं शक्तिः मं कीलकम् शनैश्चरप्रीत्यर्थे कवच जपे विनियोगः शनैश्चराय अङ्गुष्टाभ्यान्नमः मन्दगतये तर्जनीभ्यान्नमः अथोक्षयाय मध्यमाभ्यान्नमः सौरये अनामिकाभ्यान्नमः शुष्कोदराय कनिष्ठिकाभ्यान्नमः छायात्मजाय करकलकरपृष्ठाभ्यान्नमः शनैश्चराय हृदयाय नमः मन्दगतये शिरसे स्वाहा अधोक्षजाय शिखायै वषट् सौरये कवचाय हुम् शुष्कोदराय नेत्रत्रयाय औषट् छायात्मजाय अस्त्राय फट् भूर्भुवः सुवरोम् इति दिग्बन्धः ध्यानम् कृष्णाम्बरधरम् देवम् द्विभुजम् गृध्रसंस्थितम् सर्वपीडाहरम् नृणाम् ध्यायेद्ग्रहगणोत्तमम् शृणुत्वम् मुनयः सर्वे शनिपीडाहरम् शुभम् कवचम् ग्रहराजस्य शौरेरितमनुत्तमम् कवचम् देवतावासः कवचम् वज्रपञ्जरम् सर्वपीडाहरम् श्रीमत् सर्वसौभाग्यदायकम् शिरः शनैश्चरः पातु पालम् वै सूर्यनन्दनः नेत्रे छायासुतः पातु श्रोत्रे पातु यमस्तथा नासाम् वै वस्वतः पातु मुखम् मे भास्करस्तथा शुष्ककण्ठस्तु मे कण्ठम् बाहू बभ्रुस्तथैव च हृदयम् पिङ्गलः पातु कोणस्तः पार्श्वयोर्युगम् नाभिम् नीलाञ्जनः पातु कटिम् रौद्रस्तथैव च ऊरो ममान्तकः पातु यमो जानुयुगम् तथा पादो मन्दगतिः पातु सर्वाङ्गम् पातु पिप्पलः अङ्गप्रत्यङ्गकम् सर्वम् रक्षेत् सूर्यसुतस्तथा य एतत्कवचम् नित्यम् पठेत् सूर्यसुतस्य वै नटस्य जायते पीडा शनैश्चरकृता सदा जन्मस्थानगतो वापि मृत्युस्थानगतोऽपि वा रन्ध्रस्थानगतो वापि शनिपीडा न तस्य वै इत्येतत्कवचम् शौरेर्दिव्यम् ब्रह्म विनिर्मितम् शनैश्चरमङ्गलम् अवसम् त्वयि राजेन्द्र सुदुःखम् अपराजित विषेणनागराजस्य दह्यमानो दिवादिशम् ये च त्वाम् मनुजालोके कीर्तयिष्यन्त्यतन्त्रिताः मत्प्रसूतम् भयम् तेषाम् न कदाचिद्भविष्यति शौरिकृष्णरुचिश्च पश्चिममुखः सौराष्ट्रभः काश्यपो नादः कुम्भमृगर्षयोः प्रियसुहृत् शुक्रज्ञयो गृध्रकः क्षत्रिस्तशुभतो शुभो धनुगतिः चापाकृतौ मण्डले सन्तिष्ठम् चिरजीवितानि फलदः कुर्यात् सदा मङ्गलम्।